संभवति च परस्य ब्रह्मणः प्रकाशकत्वात् आकाशशब्दाभिधेयत्वम् आकाशते आकाशयति च इति। तत्र आकाशशब्दः भूताकाशपरः न इति। भूताकाशपरः न इत्युक्तौ तत्र भूधिः भूताकाशे किल वर्तते। भूताकाशपरः न इति कथं वक्तुं शक्यते चेत् योगवृत्त्या उच्यते। आकाशते आसमन्तात् काशते, तत्र स्वस्मै प्रकाशते इत्यर्थः। आकाशते इत्यस्य स्वप्रकाशम् इति नार्थः। स्वस्मै प्रकाशते इत्यर्थवर्णनं कृतं श्रुतप्रकाशिकायां। कुतः तथा अर्थवर्णनं कृतम् इति चेत् ब्रह्मणः प्रकाशकत्वात् आकाशशब्दाभिधेयत्वम् इत्यस्ति, प्रकाशकत्वम् इत्यस्ति। प्रकाशकत्वं नाम व्यवहार आनुगुण्य आपादकत्वम्। व्यवहार आनुगुण्य आपादकत्वम् इत्युक्तौ व्यवहार आनुगुण्यं किन्निष्ठम्। व्यवहार आनुगुण्यं नाम व्यवहारकर्मत्वम्। व्यवहारकर्मत्वं किन्निष्ठम्, स्वनिष्ठम्। स्वनिष्ठव्यवहारं प्रति स्वयमेव कारणं। तदेव प्रकाशकपदेन विवक्षितमिति मत्वा आकाशते इत्यस्य स्वस्मै प्रकाशते इत्यर्थवर्णनं कृतं श्रुतप्रकाशिकायां। प्रकाशयति आकाशयति इत्यस्य अन्यं प्रकाशयति इत्यर्थः। अन्यं प्रकाशयति इत्यर्थः इति एकम् अर्थम् उक्त्वा अन्यं स्वात्मने प्रकाशयति इति। अन्यं स्वात्मने प्रकाशयति इत्युक्तौ तत्र कश्चित् क्लेशः। ईश्वरः सर्वं प्रकाशयति। कस्मै प्रकाशयति, स्वस्मै प्रकाशयति इत्यर्थः। अथवा सुलभतया उच्यते आकाशते आकाशयति। आकाशते नाम प्रकाशते इत्यर्थः, अणिजन्तप्रयोगः। आकाशयति प्रकाशयति अन्यं प्रकाशयति इति सुलभतया व्युत्पत्तिद्वयम्। इदमेव व्युत्पत्तिद्वयं सर्वैरपि उच्यते, परन्तु श्रुतप्रकाशिकायाम् अन्यापि व्युत्पत्तिद्वयी उक्ता। ब्रह्मस्वरूपज्ञानमेव अन्यं स्वात्मने प्रकाशते वा, एवं प्रकाशयति वा? एवं स्वरूपज्ञानम् इति मास्तु। ब्रह्म कीदृशं वर्तते, सर्वं प्रकाशयति। तस्य भाषा सर्वमिदं विभाति इत्यस्ति किल। ब्रह्म तावत् अन्यं सर्वं भासयति किल। तस्य भाषा सर्वमिदं विभाति इति श्रुतिः वर्तते। तेषां स्वस्मै महाविषये तत्तु तथा नास्ति। अत्र तु अन्यं सर्वमपि ब्रह्म स्वस्मै प्रकाशयति इत्युक्तौ प्रत्यक्त्वम् आयाति इति भवतां शङ्का। तद्विषये ज्ञानवहिते वर्तते। तथा नास्ति। तद्विषयकज्ञानं कस्मै प्रयोजनाय, स्वस्मै प्रयोजनाय। तद्विषयकत्वं तु स्वरूपभूतस्य न, किन्तु धर्मभूतस्य। तथा नास्ति। अस्य अर्थम् अहं पुनः वर्णयामि। जीवात्मा स्वस्मै स्वयं प्रकाशते। जीवात्मा धर्मभूतज्ञानद्वारा अन्यं प्रकाशयति। परन्तु धर्मभूतज्ञानं कस्मै प्रकाशते, जीवात्मने प्रकाशते इति स्थितिः। तादृशरीतिः अत्र उच्यते। भगवान् लोके वर्तमानं सर्वं पदार्थमपि प्रकाशयति, सर्वं प्रकाशयति। यतः भगवन्तं विना प्रकाशः नास्ति। भगवन्तं विना भगवतः इच्छानुसारं सङ्कल्पानुसारं किल सर्वस्य प्रकाशो भवति। तदत्र उच्यते भगवतः सङ्कल्पानुसारेण किल सर्वस्य प्रकाशो भवति। तावानेव विषयः। तत्र तु विशेषरूपेण विचारः न कर्तव्यः। तत्र भावप्रकाशिकायाम् उक्तं परस्मै स्वार्थप्रकाशकत्वं, स्वस्मै प्रकाशमानत्वं, स्वस्मै इतरप्रकाशकत्वं वा आकाशपदप्रतिपाद्यमिति त्रयः अर्थः उक्तः इति भावप्रकाशिका। भाष्यस्य व्याख्यानं
भावप्रकाशिकायाम् एवं कृतम् अन्येषां सर्वार्थप्रकाशकत्वात् इति श्रुतप्रकाशिका वर्तते। प्रकाशकत्वात् अन्येषां सर्वार्थप्रकाशकत्वात् आकाशते आकाशयति च इति भाष्यमस्ति। भाष्ये व्युत्पत्तित्रयम् उक्तमिति भावप्रकाशिकाया अभिप्रायः। अन्येषां सर्वार्थप्रकाशकत्वम् एका व्युत्पत्तिः, आकाशते इति अपरा व्युत्पत्तिः, आकाशयति इति अन्या व्युत्पत्तिः। यथा एवं व्युत्पत्तित्रयम् तत्र उक्तम्। व्युत्पत्तित्रयस्य श्रुतप्रकाशिकानुसारेण व्याख्यानं क्रियते भावप्रकाशिकायाम् प्रकाशकत्वात् इत्यस्ति किल भाष्यम्। तस्य अर्थः परस्मै सर्वार्थप्रकाशकत्वम्। परस्मै जीवाय सर्वार्थप्रकाशकत्वम् इति एकः अर्थः। स्वस्मै प्रकाशमानत्वम्, स्वस्मै प्रकाशमानत्वम् इति आकाशते इति शब्दस्य अर्थः। अन्यं प्रकाशयति स्वात्मने इति तु स्वस्मै इतरप्रकाशकत्वम् इति तृतीया व्युत्पत्तिः। प्रथमपक्षः द्वितीयपक्षः इति पक्षद्वयं श्रुतप्रकाशिकायाम् अस्ति। प्रथमपक्षे अर्थत्रयम्, प्रथमपक्षे भाष्यानुसारेण अर्थत्रयम्। प्रथमः अर्थः परस्मै सर्वार्थप्रकाशकत्वम्, परस्मै जीवाय सर्वार्थप्रकाशकत्वम्, स्वस्मै प्रकाशमानत्वम् द्वितीय अर्थः, स्वस्मै अन्यप्रकाशकत्वम् तृतीयः अर्थः। तृतीयार्थे प्रथमार्थे च इदं वैलक्षण्यम्। प्रथमार्थे परस्मै, अत्र स्वस्मै। प्रथमार्थे सर्वार्थप्रकाशकत्वम्, अत्र अन्यमात्रप्रकाशकत्वम्, स्वव्यतिरिक्त अन्यप्रकाशकत्वम् तृतीयार्थे। एवञ्च वैलक्षण्यद्वयं वर्तते प्रथमार्थस्य तृतीयार्थस्य च। यद्वा इति कल्पः वर्तते किल, तत्र यद्वा इति कल्पे द्वितीये तु ण्यन्ताद् अन्यन्ताच्च आङ्पूर्वात् काशतेः सर्वधातुभ्यः अच् वक्तव्यः इति उच्छृत्य अच्प्रत्यये तन्त्रावृत्ति एकशेषाणाम् अन्यतमेन रूपसिद्धिरिति भावः। तत्र द्वितीयपक्षे तु अर्थवर्णनं तत्र वर्तते। द्वितीयपक्षे तु प्रकाशकत्वादिति निजन्तत्वेन अनिजन्तत्वेन च व्युत्पत्तिद्वयस्य तन्त्रोक्तिः इति द्वितीयपक्षः। तत्र तु अर्थत्रयं नास्ति, अर्थद्वयमेव सुलभतया अस्माभिः उच्यते, निजन्तत्वेन अनिजन्तत्वेन। ज्ञातं वा? द्वितीयपक्षस्तु सुलभः श्रुतप्रकाशिकायां, परन्तु तत्र प्रथमपक्षोऽपि उक्तः किल, तदा आचार्योक्तपक्षः एव स्यात्, अतः सोऽपि पक्षः ग्राह्यः। किञ्च आकाशशब्दः विशेषसार्वगुणक्षमः इति उच्यते चेदपि चेतनांशं प्रति अचेतनविशेषस्य आकाशस्य कारणत्वम् असम्भावितं किल। चेतनं प्रति अचेतनस्य आकाशस्य कारणत्वम् असम्भावितम्। तदैक्षतबहुस्यां प्रजायेय, शोकावेदबहुस्यां प्रजायेय इत्यादि वाक्य विशेषावधारित सार्वज्ञ सत्यसंकल्पत्वादि विशिष्ट अपूर्वार्थ प्रतिपादन समर्थ वाक्यार्थ अन्यथाकरणं न प्रमाण पदवीमधिरोहति। पश्यन्तु, दोषद्वयं सर्वं प्रति कारणत्वं तु नास्ति, चेतनांशं प्रति कारणत्वं तु नास्ति, एको दोषः। द्वितीयः दोषः सार्वज्ञसत्यसङ्कल्पत्वादयः बहवः अर्थाः अपूर्वतया प्रतिपादिताः एतत् प्रकरणे। सर्वेषां तावत् अन्यथाकरणं न कर्तव्यम्। एकस्य आकाशपदस्य
रूढिम् आश्रित्य सर्वेषाम् अन्यथाकरणं न युक्तम् इति त्यजेदेकं कुलस्यार्थे इति न्यायात् त्यजेत् एकं कुलस्यार्थे अयं न्यायः महाभारतीयः परन्तु अयं न्यायः शास्त्रे स्वीकृतः त्यजेदेकं कुलस्यार्थे ग्रामस्यार्थे कुलं त्यजेत् ग्रामं जनपदस्यार्थे आत्मने पृथिवीं त्यजेत आत्मार्थं पृथिवीं त्यजेत् इति कश्चित् श्लोकः वर्तते। तत्र एकस्य कुलस्य तत्र काचित् किं भवति श्रेयपरम्परा भवति इति चिन्त्यते चेत् तस्य कश्चित् कण्टकायमानः भवति तस्य त्यागः कर्तव्यः। अपूर्व अनंत विशेषण विशिष्ट अपूर्वार्थ प्रतिपादन समर्थ अनेक वाक्य गति सामान्यञ्च एकेन अनुवाद स्वरूपेण अन्यथा कर्तुं न शक्यते। गति सामान्यं नाम प्रवृत्ति सामान्यं। पूर्वमेव गति सामान्यादि सूत्रे गति शब्दस्य प्रवृत्तिः इत्यर्थवर्णनं कृतमस्ति। प्रवृत्तिर्नाम प्रकृष्टं बोधनम्। अपूर्व अनंत विशेषण विशिष्ट अपूर्वार्थः भगवान् जगत्कारणं तत्प्रतिपादन समर्थ अनेक वाक्य गति सामान्यं प्रवृत्ति सामान्यं नाम बोधनस्य एकरूपता ताम् एकरूपताम् एकेन अनुवाद स्वरूपेण वाक्येन अन्यथा कर्तुं न शक्यते। ताम् अन्यथा कर्तुं न शक्नोति एकम् अनुवाद स्वरूपं वाक्यम् इत्यर्थः। पूर्वपक्षिणा उक्तमस्ति आकाशशब्दः रूढः किल। रूढिस्तु प्रथमतः धियम् अधिरोहति। अवयवार्थ पर्यालोचन सव्यपेक्षः योगः योगाद्रूढिः बलीयसी इति तत्र समाधानम् अनेनैव उक्तप्रायम्। किमुक्तम्? आकाशः कारणमिति पूर्वपक्षः। तस्मिन् पूर्वपक्षे त्रयो दोषाः अन्यपरत्वम् आकाशशब्दस्य, एकवाक्यत्वम् अयोग्यार्थत्वम् अनुवादस्वरूपत्वम् इति चत्वारः दोषाः। अन्यपरत्वम् अयम् आकाशशब्दः अन्यपरत्वं नाम कोऽर्थः इति चेत् अयम् आकाशशब्दः अन्यपरः इत्यस्य आकाशशब्दस्य रूढिः यदि स्वीक्रियते तदानीं बाधः भवति। तत्र अन्यपरत्वं भवति। आकाशादेव समुत्पद्यन्ते इति वाक्यं जगत्कारणत्वप्रतिपादनपरम्। अन्यशब्देन जगत्कारणत्वम् उच्यते। जगत्कारणत्वप्रतिपादनपरम्। अस्य वाक्यस्य भूताकाशपरत्वे जगत्कारणत्वापेक्षया अन्यपरत्वं वक्तव्यम्। सर्वम् अन्यथा नेतव्यं किल। अन्यपरत्वापत्तिः। एकवाक्यत्वं भज्यते। एकवाक्यत्वं नाम एकमेव वाक्यम् एकवाक्यं तस्य भावः एकवाक्यत्वम्। इदम् एकमेव वाक्यं शिष्यते। अन्यानि बहूनि वाक्यानि परमात्मनः जगत्कारणत्वपराणि भवन्ति। एकवाक्यत्वम् अयोग्यार्थत्वं भवति। आकाशस्य अचेतनस्य सर्वजगत्कारणत्वं
अयोग्यार्थत्वम् अनुवादरूपत्वम् एते चत्वारः अंशाः सिद्धान्ते तावत् अनन्यपरत्वं भवति वाक्यबहुत्वं वर्तते योग्यार्थत्वं वर्तते अपूर्वत्वं च वर्तते अनुवादरूपत्वं नास्ति अपूर्वत्वं च वर्तते अत्र न्यायशिक्षणं कृतमस्ति शुकप्रकाशिकायां सर्वैरपि पृच्छते च सर्वैरपि अवश्यं पृच्छते योग्यार्थश्रुतिमूलं लिङ्गम् अयोग्यार्थश्रुतितः प्रबलमिति सिद्धान्तन्यायः श्रुतिः लिङ्गात् प्रबला इत्युक्तं परन्तु अयोग्यार्थश्रुतिः योग्यार्थश्रुति मूलं लिङ्गम् योग्यार्था या श्रुतिः तन्मूलकं लिङ्गम् अथवा तन्मूलम् इत्यस्य तस्य मूलमिति अर्थवर्णनं क्रियते चेत् तत्कल्पकं लिङ्गम् योग्यार्थश्रुतिकल्पकं लिङ्गम् अर्थस्वभावः अयोग्यार्थश्रुतितः बलवत् इति न्यायशिक्षणं कृतं यथा गङ्गाशब्दः मुख्यार्थसमर्पणक्षमः भूतलधर्मतया प्रत्यक्षसिद्ध घोषाधिकरणत्वलिङ्गविरोधेन अन्वय अयोग्यः स्वार्थप्रतिपादनक्षमत्वाभावात् श्रुत्याभासः एवञ्च योग्यार्थश्रुतिमूललिङ्गापेक्षया आकाशश्रुतिः श्रुत्याभासः इति निर्णयः अत्र कृतः इतः परं पूर्वपक्षिणा पृष्टम् आत्मशब्दः चेतनैकान्तः न भवति मृदात्मको घटः इत्यादि दर्शनादिति तत्र उच्यते यद्यपि चेतनाद् अन्यत्रापि क्वचित् आत्मशब्दः प्रयुज्यते तथापि शरीरप्रतिसम्बन्धिने आत्मशब्दः प्राचुर्येण प्रयुज्यते शरीरप्रतिसम्बन्धिने आत्मशब्दः प्राचुर्येण प्रयुज्यते आत्मा वा इदमेक एव अग्रासीत् आत्मनाकाशसम्भूता इत्यादिषु शरीरप्रतिसम्बन्धि चेतन एव प्रतीयते यथा गोशब्दस्य अनेकार्थवाचित्वमस्ति आदित्यस्य गावः इत्यत्र गोशब्दः किरणपर्यायतया प्रयुज्यते तथापि सास्नादिमानेव स्वतः प्रतीयते अर्थान्तरप्रतीतिः भवति चेत् तत्र असाधारणनिर्देशसापेक्षा सा प्रतीतिः तत्र असाधारणनिर्देशः यदि भवति तदानीं तु अर्थान्तरप्रतीतिः भवितुमर्हति आदित्यस्य गावः विकसन्ति इत्युक्तौ तत्र असाधारणनिर्देशः वर्तते विकासः इति गोः किरणरूपस्य असाधारणनिर्देशः वर्तते अतः गोशब्दस्य किरणः इति अर्थवर्णनं क्रियते तद्वत् अत्र असाधारणनिर्देशः नास्ति भूताकाशस्य परमात्मनः एव असाधारणधर्माः अत्र निर्दिष्टाः वर्तन्ते अतः स्वतः प्राप्तं शरीरप्रतिसम्बन्धि चेतनाभिधानं न बाध्यते सईक्षतलोकान्नसृजायति सो कामेन बहुस्यां प्रजाये इत्यादि तत्तद्वाक्यविशेषा एव स्थिरीकुर्वन्ति इति तत्र शरीरप्रतिसम्बन्धि चेतनः एव आत्मशब्देन स्वीकार्यः इति वाक्यान्तराण्यपि स्थिरीकुर्वन्ति इति सईक्षतलोकान्नसृजायति सो कामेन बहुस्यां प्रजाये इत्यादि तद्वाक्यविशेषा एव स्थिरीकुर्वन्ति इति एवं वाक्यविशेषावधारित अनन्यसाधारण अनेक अपूर्वार्थ विशिष्टं निखिल जगदेक कारणं सदैव सौम्य इत्यादि वाक्यसिद्धं ब्रह्मैव आकाशशब्देन प्रसिद्धवत् निर्दिश्यते निगमनं क्रियते वाक्यविशेषावधारित अनन्यसाधारण इति वाक्यविशेष इत्यत्र वि इति कर्तव्यं वाक्यशेषावधारित वाक्यशेषः उत्पद्यन्ते परायणम् इत्यादि वाक्यं तेन अवधारित अनन्यसाधारण अनेक अपूर्वार्थ विशिष्टं निखिल जगदेक कारणं स
सदैव सौम्य इत्यादि प्रापकवाक्य सिद्धं ब्रह्म तदेव आकाशशब्देन प्रसिद्धवत् निर्दिश्यते सर्वाणि वा इमानि भूतानि इत्यादि वाक्येन निर्दिश्यते इति। अत्र स्वारस्यं पश्यन्तु, प्रसिद्धवन् निर्दिश्यते इत्यत्र आकाशः प्रसिद्धवन् निर्दिश्यते इत्युक्तम्। सर्वाणि वा इमानि भूतानि इत्यत्र प्रसिद्धिः भूतेषु भाष्यकारेण नोक्ता, आकाशशब्देन प्रसिद्धवत् निर्दिश्यते इति। प्रसिद्धवत् निर्दिश्यते इति उक्तवर्तते। अत्र प्रसिद्धवन् निर्देशः सर्वाणि वा इमानि भूतानि इत्यंशे नास्ति, जगत्कारणत्वे प्रसिद्धिः अत्र विवक्षिता। इयं पङ्क्तिरस्ति श्रुतप्रकाशिकायां, तद्धर्मोपदेशात् इति पूर्वाधिकरणे उक्तम्। अत्र तु तल्लिङ्गादित्येव उक्तम्। कुतः इति चेत् इदं लिङ्गं पूर्वमेव प्रसिद्धं प्रमाणान्तरप्राप्तमिति सूचयति। तत्र तु अपहतपाप्मत्वादिः तत्रैव उपदिष्टः। अत्र तु जगत्कारणत्वं पूर्वोपदिष्टमिति कथने तात्पर्यं, प्रमाणान्तरप्रतिपन्नमिति कथने तात्पर्यं। वाक्यान्तरप्रसिद्धार्थस्य अनूदितस्य हेतुतया विवक्षितत्वात् वाक्यान्तरप्रसिद्धार्थः कः? सर्वजगत्कारणत्वं। तदेव अनूदितं हेतुतया अत्र विवक्षितम्। वाक्यान्तरप्रसिद्धार्थः सर्वजगत्कारणत्वमात्रं न, परायणत्वादिकमपि तत्सर्वम् अत्र हेतुतया विवक्षितम्। एवञ्च प्रसिद्धवन् निर्देशः इति जगत्कारणत्वांशे उच्यते श्रुतप्रकाशिकायां। लिङ्गिसम्बन्धित्वेन प्रमाणान्तर उपलब्धं हि लिङ्गं भवति इत्यपि श्रुतप्रकाशिका। लिङ्गिसम्बन्धित्वेन इत्यस्य कोऽर्थः साध्यसहचरितत्वेन प्रमाणान्तर उपलब्धं यद्भवति तदेव हि लिङ्गं भवति। वह्निसहचरितत्वेन प्रत्यक्षेण उपलब्धः धूमो लिङ्गं भवति वह्नेः। अतएव दीपे प्रसिद्धवन् निर्दिश्यमानात् जगत्कारणत्वादिलिङ्गादित्युक्तम्। एवञ्च प्रसिद्धवन् निर्देशः सर्वाणि वा इमानि भूतानि इत्यस्य न, भूतानां न, प्रसिद्धवन् निर्देशः जगत्कारणत्वस्य तत्प्रभृतेः। दीपे प्रसिद्धवन् निर्दिश्यमानात् जगत्कारणत्वादिलिङ्गादिति दीपस्य वाक्यम्। एवञ्च पूर्वम् इमानि भूतानि इत्यत्र प्रसिद्धिः इति अस्माभिः उक्तं किल, तत् शोधनीयम्। अत एव प्राणः इदमां ज्ञायते छान्दोग्ये। अत एव प्राणः इदमां ज्ञायते छान्दोग्ये। प्रस्तोत्र्या देवता प्रस्तावन्वायता इति प्रस्तुत्य कथमासा देवतेति प्राण इति होवाच। सर्वाणि वा इमानि भूतानि प्राणमेव अभिसंविशन्ति, प्राणम् अभिजिहते, सैषा देवता प्रस्तावन्वायता इति। अत्र आकाशाधिकरणस्य प्राणाधिकरणस्य च अवान्तरसङ्गतिः प्रत्युदाहरणसङ्गतिः। पूर्वम् अचेतनस्य आकाशस्य सर्वजगत्कारणत्वं न सम्भवति, सर्वजगदन्तर्गतं चेतनं प्रति आकाशस्य कारणत्वं नास्ति। अत्र तु प्राणस्य सर्वजगत्कारणत्वं सम्भवति। प्राणाधीनप्रवृत्तिकत्वं चेतनस्यापि इति दत्वा प्राणस्य चेतनं प्रति
स्थितिकारणत्वं वर्तते। अतः सर्वजगत्कारणत्वं प्राणे वर्तते, यत् आकाशे नास्ति इत्युक्तम् इति प्रत्युदाहरणसंगतिः पूर्वपक्षेण। तत्र विषयवाक्यम् इदं वर्तते, प्रस्तोतः या देवता प्रस्तावमन्वायत्ता, या देवता प्रस्तावम् अनुगता, अन्वायत्ता नाम अनुगता इति उक्त्वा कथमा सा देवता, का सा देवता इति चेत् प्राण इति होवाच। सर्वाणि एव इमानि भूतानि प्राणमेव अभिसंविशन्ति, प्राणे एव लयं प्राप्नुवन्ति, प्राणम् अभ्युज्यहते, प्राणाद् उद्गच्छन्ति, प्राणे लीयन्ते, प्राणाद् निर्गच्छन्ति, प्राणम् अभ्युज्यहते, प्राणाद् निर्गच्छन्ति। अतः प्राणादुत्पत्तिः प्राणे लयश्च उक्तः इति कृत्वा प्राणस्य जगत्कारणत्वम् उक्तम्। सैषा देवता प्रस्तावम् अन्वायत्ता, इयं देवता प्रस्तावम् अनुगता। प्रस्तावः इति पंचभक्तिषु एका भक्तिः, साम्नः पंचभक्तयः वर्तन्ते, तत्र प्रस्तावः इति एका भक्तिः। तां चेद् अविद्वान् प्रास्तोष्यः, तां प्राणदेवताम् अज्ञात्वा यदि प्रस्तावः क्रियते, मूर्धाते व्यपतिष्यते। मूर्धाते व्यपतिष्यते नाम तव मूर्धा पतिष्यति इत्यर्थः। आत्मसत्ता न भविष्यति इति व्याख्यानं कृतं सुतप्रकाशिकायां। व्यपतिष्यते इति तावत् नृन् प्रयोगः। प्रास्तोष्यः व्यपतिष्यते इति प्रयोगः द्रष्टव्यः। अत्र प्राणशब्दोऽपि आकाशशब्दवत् प्रसिद्धप्राणव्यतिरिक्ते परस्मिन्नेव ब्रह्मणि वर्तते। अत्र पूर्वपक्षः नोक्तः। प्राणशब्दः आकाशशब्द इव वायुविशेषे रूढः। आकाशप्राणशब्दौ अनितरगतिकौ रूढिभङ्गेन नेयौ इति अधीनसारावली। अनितरगतिकौ, तत्र अनितरगतिकौ न, तत्र अन्यपरत्वं नास्ति। सिद्धान्ते अनन्यपरत्वं, पूर्वपक्षे अन्यपरत्वम् उच्यते। अन्यपरत्वं जगत्कारणभिन्नपरत्वम् उच्यते। अनितरगतिकौ जगत्कारणभिन्नपरत्वं, ब्रह्मभिन्नपरत्वं। मया प्रातः जगत्कारणभिन्नपरत्वम् इत्युक्तं वा? जगत्कारणभिन्नपरत्वम् इति पूर्वपक्षी न वदति किल। सोऽपि कथञ्चित् जगत्कारणत्वम् उपपादयति किल। ब्रह्मभिन्नपरत्वम् इति उक्तम्। अन्यपरत्वम् इत्यस्य ब्रह्मभिन्नपरत्वम् इत्यर्थः। आकाशशब्दवत् प्रसिद्धप्राणव्यतिरिक्ते परस्मिन्नेव ब्रह्मणि वर्तते। तद् असाधारण निखिल जगत् प्रवेश निष्क्रमणादिलिंगात् प्रसिद्धवत् निर्दिष्टात्। प्रसिद्धवत् निर्दिष्टं लिंगं किं? निखिल जगत् प्रवेश निष्क्रमणादिलिंगं। निखिल जगतः तत्र प्रवेशः, निखिल जगतः तस्मात् निष्क्रमणं। निखिल जगत् प्रवेश निष्क्रमणादिलिंगं तत्र प्रसिद्धवन् निर्दिष्टं वर्तते। सर्वाणि हवा इमानि भूतानि
प्राणमेव अभिसंविशन्ति तत्र वै इति तु प्रसिद्धवन्निर्देशः प्राणमेव अभिसंविशन्ति इत्यत्र अन्वेति इमानि भूतानि इत्यत्र नान्वेति इदानीं पश्यामः तर्हि इदम् अधिकरणं किमर्थम् आकाशशब्दस्य या रीतिः सैव रीतिः यदि प्राणशब्दस्य भवति तर्हि इदम् अधिकरणं व्यर्थम् चेत् व्यर्थं नास्ति अधिका शङ्का काचिदस्ति तत्र या शङ्का नास्ति सा शङ्का कृत्स्नस्य भूतजातस्य प्राणाधीनस्थितिप्रवृत्त्या दर्शनात् प्रसिद्ध एव प्राणः जगत्कारणतया निर्देशमर्हति कृत्स्नस्य भूतजातस्य आकाशाधीनस्थितिप्रवृत्तिगत्वं नास्ति प्राणाधीनस्थितिप्रवृत्तिगत्वम् अस्ति अतः प्रसिद्धः प्राणः एव जगत्कारणतया निर्देशमर्हति इति जगत् इति शब्दस्य कोऽर्थः चेत् चेतनाः अचेतनाश्च इति नार्थः जगत् इति शब्दस्य कोऽर्थः चेत् अचेतनमिश्रणं चेतनम् इत्यर्थः अचेतनमिश्रचेतनं प्रत्येव प्राणः कारणम् इति वक्तुं शक्यते कथञ्चित् शुद्धचेतनं प्रति शुद्ध अचेतनं प्रति वा प्राणस्य कारणत्वं नास्ति प्राणाधीनस्थितिप्रवृत्तिगत्वं तु वक्तुं न शक्यते किल अतः श्रुतप्रकाशिकायाम् उक्तं जगत्कारणतये इति संसृष्टं प्रति कारणत्वं सम्भवति इति भावः इति तत्र प्रसिद्धनिर्देशः अस्ति अतः सदैव इत्यादि वाक्ये यथा प्रतिपादितं तथैव पूर्वं तदेव अत्रापि समाधानम् अत्रापि तर्हि ईक्षणादिकं पुनः प्राणे नास्ति तदेव सिद्धान्तः स एव अधिका शङ्का एव आकाशविषये इयं शङ्का कर्तुं न शक्यते किल सर्वस्य प्रपञ्चस्य आकाशाधीनस्थितिप्रवृत्तिगत्वं वक्तुं न शक्यते परन्तु अत्र सर्वस्य प्रपञ्चस्य प्राणाधीनस्थितिप्रवृत्तिगत्वं वक्तुं शक्यते अधिकाशङ्कायाः परिहारः शिलाकाष्ठादिषु शिलाकाष्ठादिषु चेतनस्वरूपे च व्यवभावात् संसृष्टचेतने अधीनस्थितिप्रवृत्तिगत्वम् अस्ति चेदपि शिलाकाष्ठादिषु चेतनरहिते वस्तुनि शिलाकाष्ठादिषु चेतनरहितेषु शुद्धचेतनेषु च तदभावात् प्राणायत स्थितिप्रवृत्तित्वाभावात् सर्वाणि हवा इमानि भूतानि प्राणमेव अभिसंविशन्ति प्राण अभ्युज्जिहते इति नोपपद्यते इति अतः प्राणः परमात्मैव अत्र व्युत्पत्तिः प्राणयति सर्वाणि भूतानि इति कृत्वा परं ब्रह्मैव प्राणशब्देन अभिधीयते अतः प्रसिद्ध आकाशप्राणादेः अन्यदेव निखिलजगदेककारणम् अपगतपात्मत्व सार्वज्ञसत्यसङ्कल्पत्वादि अनन्तकल्याणगुणगणम् परं ब्रह्मैव आकाशप्राणादिशब्दाभिधेयमिति सिद्धम् अत्र अतः इत्यनेन एतावान् ग्रन्थः किमर्थं कृतः इति चेत् अत्र पेटिकायाः समाप्तिं सूचयति आकाशप्राण अधिकरणद्वयम् एका पेटिका अन्तस्तद्धनोपदेशादिति अधिकरणम् आनन्दमयाधिकरणशेषः ईक्षत्यधिकरणम् आनन्दमयाधिकरणं च एका पेटिका अत्र आकाशाधिकरणे प्राणाधिकरणे च आकाशशब्दवाच्यः परमात्मा प्राणशब्दवाच्यः परमात्मा इति स्थाप्यते तत्र परमात्मा असाधारणलिङ्गं वर्तते परमात्मा असाधारणलिङ्गात् आकाशशब्दवाच्यः
प्राणशब्दवाच्यः परमात्मा इति अत्र निर्णयः कृतः। ज्ञातं वा? अतः प्रसिद्धाकाशप्राणादेः अन्यदेव निखिलजगदेककारणम् आपहतपात्मत्व सार्वज्ञ सत्यसङ्कल्पत्वादि अनन्तकल्याणगुणगणम् परं ब्रह्मैव आकाशप्राण आदिशब्दाभिधेयम् इति सिद्धम् इति। प्राणयति नाम रक्षति तथा प्राणिति प्राण अनिति इत्युक्तौ जीवति इत्यर्थः प्राणयति इत्यस्य जीवयति इत्यर्थः अनरक्षणे इत्यपि धातुरस्ति प्राणिति इत्युक्तौ जीवयति इत्यर्थः न भवति प्राणिति इत्युक्तौ जीवति इत्येव अर्थः प्राणयति अवरक्षणे इति धातु अवरक्षणे इति धातुः अनिति इत्युक्तौ जीवति इत्येव अर्थः इतः परं ज्योतिरधिकरणम् उच्यते अस्मिन् अधिकरणे अनन्तराधिकरणे च भगवतः यः असाधारणो धर्मः जगत्कारणत्वरूपः तेन धर्मेण भगवतः असाधारणधर्मः जगत्कारणत्वम् तेन धर्मेण आकाशशब्दवाच्यः प्राणशब्दवाच्यश्च परमात्मा इति निर्णयः पूर्वं कृतः तथा अत्र न क्रियते जगत्कारणत्वव्याप्यो यो धर्मः तेन धर्मेण ज्योतिषशब्दवाच्यः परमात्मा प्राणशब्दवाच्यः परमात्मा इत्युच्यते अनन्तराधिकरणे इन्द्रप्राणाधिकरणे प्राणशब्दवाच्यः परमात्मा इत्युच्यते तस्य इन्द्रप्राणाधिकरणमिति कुतः नामकरणमिति चेत् पूर्वोक्तप्राणाधिकरण अभेदभ्रमवारणाय तत्र इन्द्रः प्राणोऽस्मि प्रज्ञात्मा इत्युक्तवान् इन्द्रः प्राणोऽस्मि प्रज्ञात्मा इत्युक्तवान् अतः इन्द्रः प्राणः इति आत्मानम् उक्तवान् इति कृत्वा इन्द्रप्राणाधिकरणम् इत्युच्यते तत्र इन्द्रशब्द वाच्यः कः इति तत्र विचारः नास्ति तत्रापि प्राणशब्दवाच्यः कः इति विचारः अतः परं जगत्कारणत्वव्याप्तेन येन केनापि निरतिशय उत्कृष्टगुणेन जुष्टम् येन केनापि निरतिशय उत्कृष्टगुणेन जुष्टम् ज्योतिः इन्द्रादिशब्दैः अर्थान्तरप्रसिद्धैरपि अभिधीयमानम् जुष्टम् ज्योतिरिन्द्रादिशब्दैः ज्योतिशब्दः इन्द्रशब्दः प्राणशब्दः इत्यादि शब्दैः अर्थान्तरप्रसिद्धैः ज्योतिशब्दः इन्द्रशब्दः प्राणशब्दश्च अर्थान्तरप्रसिद्धः तेन शब्देन अभिधीयमानम् परं ब्रह्मैव जगत्कारणत्वरूपधर्मेण परब्रह्मत्वम् अत्र स्थापितम् अत्र तु जगत्कारणत्वव्याप्यधर्मेण परब्रह्मत्वं स्थाप्यते इति विशेषः इदम् अवान्तरपेटिका संगतिः पूर्वे मया उक्ता पूर्वं कारणत्वेन धर्मेण परब्रह्मत्वं स्थापितम् इदानीं कारणत्वव्याप्तधर्मेण परब्रह्मत्वं स्थाप्यते तत्र अवान्तरसङ्गतिः का इति चेत् प्राणः वायुविशेषः ज्योतिः तेजोविशेषः अतः आकाशप्राण ज्योतिषां क्रमः भवति प्रथमतः आकाशशब्दस्य परब्रह्मवाचित्वम् अनन्तरं प्राणशब्दस्य परब्रह्मवाचित्वम् उक्तम् इदानीं ज्योतिषशब्दस्य परब्रह्मवाचित्वम् उच्यते इयं सङ्गतिः समीचीना वर्तते श्रुतप्रकाशिकायां वर्तते आकाशप्राणज्योतिषां क्रमो युक्तः इति
ज्योतिश्चरणाभिधानात् इति सूत्रम् इदमाम्ना छान्दोग्ये इदम् अधिकरणं यद्यपि अत्यन्तं लघुभूतं भवति विचार्यांशः वर्तते एव अत्र अथ यत् अतः परः दिवो ज्योतिः कथम् अन्वयः इति चेत् दिवः परः ज्योतिः दीप्यते अत्र विश्वतः पृष्ठेषु सर्वतः पृष्ठेषु इत्यस्ति किल विश्वतः इत्यत्र विश्वशब्दः व्यष्टिपरः सर्वशब्दः परिशेषात् समष्टितत्त्वपरः पृष्ठशब्दः उपरितन भागपरः व्यष्टेः उपरि समष्टितत्त्वस्य उपरि इति व्याख्यानं कृतमस्ति श्रुतप्रकाशिकायां व्यष्टि विवक्षया विश्वतः सर्वतः इत्युक्तम् अनुत्तमेषु स्वस्मात् अन्यः उत्तमः नास्ति इति अनुत्तमः विश्वतः पृष्ठेषु सर्वतः पृष्ठेषु अनुत्तमेषु न विद्यते उत्तमः येषां ते अनुत्तमाः अनुत्तमेषु उत्तमेषु लोकेषु ज्योतिः दीप्यते दिवः परः ज्योतिः दीप्यते इत्युक्तम् दिवः परः इत्यस्ति द्विलोकः नाम अप्राकृतस्थानं श्रीवैकुण्ठस्थानं श्रीवैकुण्ठस्थानाद् उपरि ज्योतिः दीप्यते इति सिद्धान्ते वाक्यार्थः इदानीं ज्ञातं वा अथ यद् दिवः अतः दिवः परः ज्योतिः दीप्यते विश्वतः पृष्ठेषु सर्वतः पृष्ठेषु अनुत्तमेषु उत्तमेषु लोकेषु वैकुण्ठलोकेषु दिवः परः ज्योतिषशब्दितः परमात्मा दीप्यते इति सर्वोत्तमस्थानविशेषेषु श्रीवैकुण्ठाख्यस्थानेषु परमात्माख्य ज्योतिः दीप्यते इति सिद्धान्ते अर्थः पूर्वपक्षे अर्थः कः इति स्वयमेव टीकाकारः वदति विश्वतः कृत्स्नभूमिप्रदेशात् उपरितनेषु सर्वतः कृत्स्न अन्तरिक्षप्रदेशात् पृष्ठतः पृष्ठेषु बहिर्भूतेषु अतः आदित्यपरतया व्याख्यानं क्रियते दिवः परः द्युलोकाद् उपरि ज्योतिः दीप्यते आदित्यरूपं ज्योतिः दीप्यते विश्वतः पृष्ठेषु भूमिप्रदेशाद् उपरि सर्वतः पृष्ठेषु अन्तरिक्षप्रदेशाद् उपरि अनुत्तमेषु उत्तमेषु सर्वोत्तमेषु लोकेषु सर्वम् आपेक्षिकम् वायुश्च अन्तरिक्षञ्च एतद् अमृतम् इति तयोः अमृतत्वं नित्यत्वम् उक्तं किल तत् नित्यत्वम् आपेक्षिकम् इत्युक्तं तद्वत् अत्रापि आपेक्षिकं तत्र किं भवति अनुत्तमत्वम् उत्तमत्वं च वक्तव्यम् इदं वाव तत् यदिदम् अस्मिन् अन्तःपुरुषे ज्योतिः पूर्वपक्षे एवम् उच्यते सिद्धान्ते एवं वक्तव्यम् त्रिपाद्विभूतेः उपरि दीप्यमानं ज्योतिः कौक्षेयज्योतिषा एकमेव अस्माकं शरीरे अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः
प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् इति अस्माकम् उदरे भगवानेव ज्योतिस्वरूपेण वर्तते। इदं ज्योतिः तत्र विद्यमानञ्च ज्योतिः अभिन्नमेव इति सिद्धान्ते अर्थः। पूर्वपक्षे तु अयं सूर्यः सूर्याख्यज्योतिः तत्र कौक्षेयज्योतिश्च अभिन्नमेव इति ज्ञायते वा? ज्योतिष्वेन रूपेण अभिन्नत्वम् उच्यते। तत्र संशयः किमयं ज्योतिषशब्देन निर्दिष्टः निरतिशयदीप्तियुक्तः अर्थः प्रसिद्धम् आदित्यादिज्योतिरेव कारणभूतं ब्रह्म उत समस्तचेचिद्वस्तुजात विसजातीयः परमकारणभूतः अमितभावः सर्वज्ञ सत्यसंकल्पः पुरुषोत्तमः इति। ज्योतिषशब्देन निर्दिष्टः निरतिशयदीप्तियुक्तः प्रसिद्धम् आदित्यादिज्योतिरेव कारणभूतं ब्रह्म। कारणभूतं ब्रह्म इति योजनीयम्। आदित्यादिज्योतिरेव अत्र उच्यते। कारणभूतं ब्रह्म इति पङ्क्तिरस्ति किल? कारणभूतं ब्रह्म इत्युक्तौ भोः अत्र ब्रह्मैव कारणम् इत्युक्तम्। अतः कारणस्य ब्रह्मत्वं वक्तव्यम्। वेदान्तेषु जगत्कारणमेव उपास्यं भवति, जगत्कारणत्वं च वक्तव्यम्। ज्योतिः इति अत्र उक्तमस्ति छान्दोग्ये। अतः ज्योतिषशब्दवाच्यम् आदित्यादिकमेव कारणभूतं ब्रह्म इति वक्तव्यम् इति। अत्र कश्चित् प्रश्नः भवति, भोः आकाशस्थल्लिङ्गादित्यत्र सर्वकारणत्वम् उक्तम्, श्रुतौ सर्वकारणत्वम् उक्तम्। इदं सर्वकारणत्वम् अन्वेतव्यम्। सर्वकारणत्वस्य अन्वयः वक्तव्यः आकाशशब्दवाच्ये। अतः प्रसिद्धाकाशः सर्वकारणम् तदेव ब्रह्म इत्युक्तम्। तत्र तु वक्तव्यता अस्ति। अत्र किमस्ति? अत्र तु जगत्कारणत्वं तु नोक्तं किल। कोऽपि धर्मः उक्तः, तद्धर्माश्रय आदित्यः इति कथने का अनुभूतिः? तद्धर्माश्रयः आदित्यः इति कथने का अनुभूतिः? ज्ञातं वा? चेत् निरतिशयदीप्तिः अत्र उक्ता वर्तते। अथ एतः परो दिवो ज्योतिर्दीप्यते इति निरतिशयदीप्तिः उक्ता वर्तते। निरतिशयदीप्तियुक्तत्वं पूर्वपक्षेपि इष्टं, सिद्धान्तेपि युक्तम्। निर्तिशयदीप्तियुक्तत्वरूपधर्मः कारणत्वव्याप्यधर्मः इति कृत्वा तदेव कारणभूतं ब्रह्म, आदित्यादिकमेव कारणभूतं ब्रह्म इति पूर्वपक्षी मन्यते। सिद्धान्ती वदति समस्तचेचिद्वस्तु विसजातीयः परमकारणभूतः। समस्तचेचिद्वस्तु विसजातीयः इति कथनं सिद्धान्ते। समस्तचिदिचिद्वस्तु विसजातीयः परमकारणभूतः अमितभावः सर्वज्ञ सत्यसंकल्पः पुरुषोत्तमः इति। एतेव पूर्वपक्षः किं युक्तम्? प्रसिद्धमेव ज्योतिः इति वदति। प्रसिद्धमेव ज्योतिः इति पूर्वपक्षः। कुतः? प्रसिद्धवन् निर्देशेऽपि आकाशप्राणादिवत् स्ववाक्योपात्त परमात्मव्याप्तलिङ्गविशेष अदर्शनात्। अत्रापि अथ यदतः परो दिवो ज्योतिर्दीप्यते विश्वतः पृष्ठेषु इत्यत्र अथ यदतः इति यच्छब्दनिर्देशः वर्तते। यच्छब्दनिर्देशः तत्र अनुवादद्योतकः। कृष्णयजुर्वेदेपि यो हि प्राप्तिः इत्युच्यते। यत्र कुत्रापि पदपाठे यच्छब्दः वा हि शब्दो वा यदि आगच्छति तदनन्तर वेष्टनपदमस्ति किल, वेष्टनपदमिति भवति। वेष्टनपदं नाम निर्वपति।
सामान्यतः निर्वपति इत्यत्र निरिति वपति इति पदच्छेदः, निहि वपति इति पदच्छेदः, निहि वपति इति पदच्छेदः ज्ञायते वा? यदि यदि तत्र वेष्टनं भवति, वेष्टनं निर्वपति इत्येव पदम्, तदानीं वेष्टनं वक्तव्यं, निर्वपति इति निहि वपति वक्तव्यं। यत्र यच्छब्दो वा हि शब्दो वा भवति तदनन्तरं पञ्चपदानां मध्ये यदि निर्वपति, निर्वपेत् इत्यादि शब्दाः आगच्छन्ति तदानीं पदच्छेदः नास्ति। निहि वपति निरिति वपति निरिति वपेत् इति पदच्छेदः न भवति। तानि निर्वपेत्, निर्वपति, उपवपति इत्येव भविष्यति। स्वरोऽपि तदनुसारेण भवति। एकम् उदाहरणं वदामि, भवता ज्ञातम् उदाहरणं वदामि। यन्नवमीतन्नवनीतमभवद्यदसत्पत्तत्सत्पिरभवत्, इदं भवता न ज्ञायते। उदयशान्तिपाठे वर्तते किल, अत्रैव प्रकरणे द्वितीयप्रश्ने एव वर्तते। यावामिन्द्रावरुणाय दव्यातनोस्त एवमगम्भसोमुच्यतम्, यावामिन्द्रावरुणा सहस्या रक्षस्या तेजस्यातनोस्त एवमगम्भसोमुच्यतम्, यो वामिन्द्रावरुणा भद्रमोस्रामस्तं वामेतेनावेदे, यो वामिन्द्रावरुणाद्विपात्सु पशु। तत्र न भवति, तत्र तादृशशब्दः नास्ति। तत्र वस्तुतः इन्द्रावरुणा इति शब्दः सर्वदा वेषणशब्दः एव। यच्छब्दः तत्र वर्तते, यावामिन्द्र यो वा तत्र भवति। अस्तु, तत्र अनावश्यकम्। अत्र यच्छब्दः हि शब्दश्च भवति चेत् तत्र अनुवादरूपत्वम् इति एतदर्थं मया उक्तम्। स्वरोऽपि विद्यते वेदे। अत्र यदतः परो दिवो ज्योतिः इत्यत्र यच्छब्दः वर्तते। यच्छब्दयोगेन प्रसिद्धोन्निर्देशः लभ्यते। प्रसिद्धोन्निर्देशेन आकाशप्राणशब्दः यथा वा यतो वा इमानि भूतानि जायन्ते इत्यत्र उक्तं जगत्कारणं वदति इति पूर्वपक्षे इदं तु अनुवादस्थं पदं वर्तते। अतः कुत्रचित् कारणविशेषः निर्णीयते चेत् तस्यैव अनुवादः कर्तुं शक्यते। कारणविशेषः कुत्र निर्णीतः, कदा सदैव सौम्येदमग्राधीन् इत्यादौ निर्णीतः इति उक्तं किल। सन्न्यायः अत्रापि आगच्छति किल चेत् सः न्यायः तल्लिङ्गात् अत एव इति सूत्रकारेण उक्तः। अत्र तु कारणत्वलिङ्गं किमपि नास्ति, स्ववाक्योपात्त परमात्मव्याप्तलिङ्गविशेषः नास्ति। अथ यततः परो दिवो ज्योतिर्दीप्यते विश्वतः पृष्ठेषु सर्वतः पृष्ठेषु अनुत्तमेषु उत्तमेषु लोकेषु इत्यत्र स्ववाक्योपात्त परमात्मव्याप्तलिङ्गं किमपि नास्ति। अतः परमपुरुषप्रत्यभिज्ञानम् अत्र नास्ति। परमपुरुषप्रत्यभिज्ञानं नास्ति। तत्र भवता वक्तुं शक्यते परमपुरुषव्याप्तलिङ्गं नास्ति इति कथं सिद्धान्ते वक्ष्यते किल इति चेत् तस्य अभिप्रायः आपादतः परमपुरुषव्याप्तं लिङ्गं किमपि नास्ति। कारणत्वविशेषः लिङ्गं नास्ति। परमपुरुषव्याप्तलिङ्गं कारणत्वम् इति मत्वा कारणत्वमत्र नोक्तं किल इति प्रष्टुरभिप्रायः। किञ्च कौक्षेयज्योतिष ऐक्योपदेशः वर्तते। तर्हि कौक्षेयज्योतिः, कुक्षिस्थज्योतिः प्रसिद्धं ज्योतिः, तेन ऐक्येन उपदिष्टं ज्योतिः प्रसिद्धमेव भवेत्। कौक्षेयज्योतिष ऐक्योपदेशाच्च प्रसिद्धमेव ज्योतिः।
कारणत्वव्याप्त निरतिशय दीप्तियोगा जगत्कारणं ब्रह्मेति। तर्हि प्रसिद्धमेव ज्योतिः स्वीकार्यम्। यदि प्रसिद्धमेव ज्योतिः स्वीक्रियते तर्हि जगत्कारणम् इति कथं लभ्यते इति चेत् कारणत्वव्याप्त्या निरतिशय दीप्तिः अत्र उच्यते। कारणत्वव्याप्य निरतिशय दीप्तियुक्तत्वात् जगत्कारणं भवति। तत्र कश्चित् प्रश्नः भवति पूर्वपक्षस्य उपरि, कारणत्वव्याप्य निरतिशय दीप्तियोगात् जगत्कारणं तदेव प्रसिद्धमेव ज्योतिः इत्युच्यते किल। तर्हि कारणत्वव्याप्य निरतिशय दीप्तियोगात् कारणत्वेन पूर्वं निर्दिष्टं सदादिवाक्येन लब्धं ब्रह्मैव स्वीक्रियतां चेतनाचेतनविलक्षणम् इति प्रश्नः भवितुमर्हति किल। इति चेत् तत्र प्रश्नः ज्ञायते वा? इदं भावप्रकाशिकायां तत्र पृष्टमस्ति एवं कारणत्वव्याप्त निरतिशय दीप्तियोगादिति उत्तरग्रन्थः विरुध्येत भाष्ये परमात्मव्याप्त लिंगविशेष अदर्शनादिति पूर्वमुक्तम्। उत्तरत्र कारणत्वव्याप्त निरतिशय दीप्तियोगात् इत्युक्तम्। उत्तरग्रन्थेन विरोधः भवति इति भावप्रकाशिकायां पृष्टम्। व्याप्यव्याप्यस्य सुतरां व्याप्यत्वमिति नियमात् परमपुरुषव्याप्यं जगत्कारणत्वं तद्व्याप्यं निरतिशयदीप्तियुक्तत्वम् इति कृत्वा निरतिशयदीप्तियुक्तत्वम् अस्ति इति कृत्वा जगत्कारणत्वं तत्र उच्यते चेत् परमात्मत्वं कुतः वक्तुं न शक्यते, परमपुरुषत्वं कुतः वक्तुं न शक्यते। अत्र समाधानम् उच्यते। विस्तरेण पूर्वपक्षः तत्र स्थापितः भावप्रकाशिकायां। समाधानमात्रम् अहं पठामि। आकाशप्राणादौ इव जगत्कारणत्वादिरूप ब्रह्मलिंग अनुपलम्भात् न परमात्मपरत्वम् इत्येव पूर्वपक्षिणः सम्भ्रमः। आकाशप्राणशब्दस्थले यथा वा जगत्कारणत्वरूप ब्रह्मलिंगं वर्तते तादृशं ब्रह्मलिंगं जगत्कारणत्वरूपम् अत्र न लभ्यते। अतः ज्योतिषशब्दाभिधेयं परमात्मा न इत्येव पूर्वपक्षिणः अभिप्रायः। तर्हि प्रश्नः क्रियते, निरतिशयदीप्तियुक्तत्वरूपं जगत्कारणत्वव्याप्यं किञ्चित् वस्तु लभ्यते किल अत्र इति चेत् अथ यततः परो दिवो ज्योतिर्दीप्यते इत्यत्र दीप्तिमात्रप्रतीतावपि निरतिशयदीप्तिः न प्रतीयते। दीप्यते इति श्रूयमाणा दीप्तिश्च रूपवत्पदार्थनिष्ठा भवतीति अभिप्रेतमिति दीप्तेः अपरमात्मत्वहेतुतये उपन्यासेन कारणत्व आक्षेपकतया अनुपन्यासात्। तत्र अयमाशयः तत्र प्रसिद्धमेव ज्योतिः कारणत्वव्याप्त निरतिशयदीप्तियोगात् जगत्कारणं ब्रह्मेति इत्युक्तम्। भावप्रकाशिकाकाराः वदन्ति अथ यततः परो दिवो ज्योतिर्दीप्यते इत्यत्र दीप्तिमात्रमेव प्रतीयते, निरतिशयदीप्तिः न प्रतीयते। दीप्यते इति श्रूयमाणा दीप्तिश्च रूपवत्पदार्थनिष्ठा, रूपवत्पदार्थनिष्ठा दीप्तिरेव। अतः दीप्यते इति प्रसिद्धो निर्देशः वर्तते। दीप्यते इति वर्तमाननिर्देशेन दीप्तिः प्रसिद्धा इति लभ्यते। प्रसिद्धा दीप्तिः रूपवत्पदार्थनिष्ठैव किल। भगवता या दीप्तिः सा तावत् प्रसिद्धा भवति वा? दीप्यते इति वक्तुं शक्यते वा? भगवान् दृश्यते इति कोऽपि वदति वा? अतः दीप्यते इति
उक्ता दीप्ति रूपवत् पदार्थनिष्ठा एवंच कारणत्व आक्षेपकतया दीप्ति न उपन्यस्ता इति वदति। प्रसिद्धम् आदित्यादिज्योतिरेव ज्योतिषशब्दितम् इति पूर्वपक्षी वदति। न तत्र सूर्यो भाति न चन्द्रतारकम् नेमा विद्युतो भान्ति इति वाक्यप्रतिपाद्य आदित्याद्यभिभावक तेजसा ऐक्य अभ्युपगम अयोगात्। पूर्वपक्षी आदित्यादिज्योतिरेव इति वदति। न तत्र सूर्यो भाति न चन्द्रतारकम् नेमा विद्युतो भाति कुतोऽयमग्निः तमेव भान्तमिति न तत्र तस्मिन् भगवति परमात्मनि भासमाने सति एतत् सर्वं न भासते इति कथनेन तत्र आदित्याद्यभिभावक तेजसा भगवद्रूपेण अस्य ज्योतिषः ऐक्यं वक्तुं न शक्यते पूर्वपक्षिणा। यतः इदं ज्योतिः पूर्वपक्षि मते आदित्यरूपं ज्योतिः। पूर्वपक्षि मते इदं ज्योतिः आदित्यरूपं ज्योतिः। अस्य ज्योतिषः परमात्मना ऐक्यं तु वक्तुं न शक्यते। अतः प्रसिद्धम् आदित्यादिज्योतिरेव इति पूर्वपक्षः। तर्हि किम् उक्तमस्ति? यस्याः पंक्तेः अर्थः कः? कारणत्वव्याप्त निरतिशय दीप्ति योगात् जगत्कारणं ब्रह्म इति पंक्तेरर्थः कः? अस्तु, अत्र उक्ता दीप्तिः निरतिशय दीप्तिः इति पूर्वपक्षिणः अपि अभिप्रायो नास्ति। तेन वक्तुं न शक्यते। आदित्यादिज्योतिः इति पूर्वपक्षं विधाय निरतिशय दीप्तिः आदित्ये वर्तते इति कथनं पूर्वपक्षिणः अपि असम्मतम्। तर्हि अस्याः पंक्तेरर्थः कः? कारणत्वव्याप्त निरतिशय दीप्तियोगात् कथम् उक्तम् इति चेत् कारणवाक्य समन्वयाध्याय संगति लोभात् अयोगव्यवच्छेदार्थ प्रथमपाद संगति लोभाच्च परमात्म कारणत्व आक्षेप पर्यवसाय्यपि प्रसजेत् इति अभिप्रायः। इदं किमर्थम् उक्तम् इति चेत् कारणवाक्य समन्वयः अध्यायार्थः। कारणवाक्यानां समन्वयः अध्यायार्थः। अनन्तरम् अयोगव्यवच्छेदपादः इति उच्यते। तत् संगतिलोपः भवति। अयोगव्यवच्छेदलोपः नाम ब्रह्मायोगव्यवच्छेदः अथवा ब्रह्मत्वायोगव्यवच्छेदः। कारणत्वायोगव्यवच्छेदः इति मास्तु। तथा मया पूर्वम् उक्तमस्ति। स्वामिभिस्तु एवं लिखितमस्ति ब्रह्मायोगव्यवच्छेदः इति। ब्रह्मायोगव्यवच्छेदः चिदचिद्वस्तु विलक्षण आयोगव्यवच्छेदः इति। चिदचिद्वस्तु विलक्षण आयोगव्यवच्छेदः तद् भवतु। तथा भवितुमर्हति। इदानीं किम् आयाति? जगत्कारणं ब्रह्म इति पदद्वयं भाष्ये पठितम्। ब्रह्मयोगव्यवच्छेदः पादार्थः, अतः ब्रह्म इत्युक्तम्। कारणवाक्यसमन्वयः अध्यायार्थः, अतः कारणम् इत्युक्तम्। तदुभयमपि कथं वक्तव्यम् इति चेत् कथञ्चित् वक्तव्यं किल। अतः कारणत्वव्याप्य निरतिशय दीप्तियोगात् परमात्मकारणत्व आक्षेप पर्यवसानमपि प्रसजेदित्युच्यते। तदपि अस्ति इत्युच्यते। तदपि कर्तव्यम् आपदितम् इति अभिप्रायः। तदपि कर्तव्यम् आपदितम् इति। अन्यथा पूर्वोत्तरग्रन्थयोः विरोधः भवति। ज्ञायते वा? पूर्वं तु जगत्कारणत्वम् अत्र नोक्तम् इत्युक्तम्। इदानीं जगत्कारणत्वं व्याप्यधर्मः अस्ति इत्युच्यते। तर्हि तु प्रश्नः एव नास्ति किल इति चेत् जगत्कारणत्वं व्याप्यधर्मः अपि अयं भवेदित्यर्थः। जगत्कारणत्वं व्याप्यधर्मोऽपि अयं भवेदित्यर्थः।
सुतप्रकाशिकायामपि दीप्यते इति श्रूयमाणा दीप्तिश्च रूपवत् पदार्थनिष्ठा भवतीति अभिप्रेतम् अस्यापि हेतोः परिहरिष्यमाणत्वादित्यस्ति। रूपवत् पदार्थनिष्ठा इति कथनेन अत्र निरसय दीप्तिः उक्ता दीप्तिः रूपवत् पदार्थमात्रनिष्ठा तया तावत् जगत्कारणत्वम् अनुमातुं न शक्यते। तथापि तदपि प्रसजे संगति लोभात् तदपि प्रसजेदिति अभिप्रायः। एवं प्राप्ते प्रत्यक्षमये ज्योतिश्चरणाभिधानात् दुसंबन्धितया निर्दिष्टं निरतिशय दीप्तियुक्तं ज्योतिः परौ पुरुष एव। कुतः पादोस्य सर्वा भूतानि त्रिपादस्यामृतं देवी इत्यस्ति इति अस्यैव द्युसंबन्धिनः चरणत्वेन सर्वभूताभिधानात् ज्योतिश्चरणाभिधानात् तत्र द्युसंबन्धितया निर्दिष्टं निरतिशय दीप्तियुक्तं ज्योतिः द्युसंबन्धितया निर्दिष्टं निरतिशय दीप्तियुक्तं ज्योतिः परमपुरुष एव। कुतः पादोस्य सर्वा भूतानि त्रिपादस्यामृतं दिवि इत्यस्यैव अस्यैव द्युसंबन्धिनः समानाधिकरणप्रयोगः अस्यैव द्युसंबन्धिनः चरणत्वेन सर्वभूताभिधानात् इत्यर्थः। सर्वभूतानि द्युसंबन्धिनः अस्य चरणत्वेन अभिहितानि। सर्वभूतानि यस्य चरणत्वेन अभिहितानि भवन्ति सः परमात्मे भवितुमर्हति। प्रसिद्धम् आदित्यादि ज्योतिः सर्वभूतचरणकं न भवति। सर्वभूतचरणकं न भवति। ज्ञातं वा? चरणं पादः। अन्य कोऽपि अर्थः अस्ति वा? चरणम् इत्यस्य अन्यः अर्थः चरणं न पादः एव। तद् चरणाभिधानात् इति चरण इति अभिधानात् इति शब्दस्य प्रकारः अर्थः। इति शब्दस्य प्रकारः चरणत्वेन अभिधानात् चरणत्वेन अभिधानात् इत्यस्ति किल। चरणस्य अभिधानात् इत्युक्तापि चरणत्वेन अभिधानं लभ्यते। चरणत्वविशिष्ट अभिधानं चरणत्वप्रकारक अभिधानमेव। चरणत्वप्रकारक ज्ञानानुकूल शब्दव्यापारः। ज्योतिषशब्दवाच्यं परं ब्रह्म अभिधीयमान सर्वभूतचरणकत्वात्। अभिधीयमान सर्वभूतचरणकत्वात्। अत्र कश्चित् विषयः वर्तते। तदर्थमेव मया इदं व्याख्यानम् आश्रितम्। ज्योतिश्चरणाभिधानात् इति सूत्रमस्ति। पादोस्य सर्वा भूतानि इति वाक्यम् उपात्तं वर्तते। किं वक्तव्यम्? ज्योतिःपादाभिधानात् इति किल वक्तव्यम्। पादाभिधानात् इति किल वक्तव्यम्। चरणाभिधानात् इति कुतः उक्तमिति चेत् अंशो नानाव्यपदेशात् अन्यथा चापि दाशकितवादित्वम् अधीयत एके इति सूत्रम्। तत्र मन्त्रवर्णादि सूत्रमस्ति। अंशो नानाव्यपदेशात् अन्यथा चापि दाशकितवादित्वम् अधीयत एक इति सूत्रेण जीवाः ब्रह्मणः अंशाः। जीवाः ब्रह्मणः अत्यन्तं भिन्नाः न भवन्ति। अभिन्नाः अपि न भवन्ति। परन्तु शरीरभूताः इति बादरायणेन भणितम्। तत्र मन्त्रवर्णादिसूत्रम्। तत्र पादोस्य सर्वा भूतानि इति मन्त्रवर्णः स्वीकृतः। मन्त्रवर्णादिसूत्रे विषयवाक्यत्वेन पादोस्य सर्वा भूतानि इति स्वीकृतं वर्तते। उत्तरत्र अधिकरणे पादोस्य सर्वा भूतानि इति वाक्यमेव उपात्तम्। तत्र पादशब्दस्य अंशपरत्वं वक्तव्यम्। समांशत्वं वा असमांशत्वं वा न विवक्षितं वर्तते।
यतः चेतना सर्वेपि भगवतः अंशाः इत्युक्तौ तत्र चतुर्थभागः इति नास्ति किल, तत्र असमांशपादः विवक्षितः। तत्र अत्र तु समांशपादः विवक्षितः, अत्र तु समांशपादः विवक्षितः। अत्र ज्योतिश्चरणाभिधानादित्यत्र उभयसाधारण्येन सूत्रकारेण चरणाभिधानादित्युक्तम्। समांश असमांश साधारण्येन चरणाभिधानादित्युक्तम्। अयं भावः उभयत्रापि विषयवाक्यमेव एकमेव। तत्र तु समांशवाचित्वं तु त्यक्ष्यते, अत्रापि त्यक्तव्यम्। अत्र तु समांशवाचित्वं स्वीक्रियते चेत् तत्र अन्वयः न भविष्यति, उत्तरत्र अन्वयः न भविष्यति। यतः श्रुतिः एका किल, अतः उभयसाधारण्येन चरणाभिधानादित्युक्तम्। पादोस्य सर्वा भूतानि त्रिपाद अस्य अमृतं दिवि इत्यस्यैव द्युसम्बन्धिनः चरणत्वेन सर्वभूताभिधानात् एतदुक्तं भवति। यद्यपि अथ यततः परो दिवो ज्योतिः इत्यस्मिन् वाक्ये परमपुरुष असाधारणलिङ्गं नोपलभ्यते, अत्र परमपुरुष असाधारणलिङ्गं तु नोपलभ्यते, तथा पूर्ववाक्ये द्युसम्बन्धितया परमपुरुषस्य निर्देशात् इदमपि द्युसम्बन्धि ज्योतिः स एवेति प्रत्यभिज्ञायते। पूर्ववाक्ये द्युसम्बन्धितया परमपुरुषस्य निर्देशः वर्तते इति कृत्वा इदमपि द्युसम्बन्धि ज्योतिः स एव इति। पूर्ववाक्यं किमिति चेत् इदमेव। अथ यतः परो दिवो ज्योतिर्दीप्यते इत्यत्र द्युसम्बन्धितया उच्यमानं ज्योतिः किमिति पृष्टं। तत्र वदति पूर्ववाक्ये पूर्वमेव पादोस्य सर्वाभूतानि इति वाक्यमस्ति। त्रिपादस्यामृतं दिवि इत्यस्ति, त्रिपादस्यामृतं दिवि इत्यस्ति। पूर्वस्मिन् वाक्ये द्युसम्बन्धितया त्रिपाद अस्य अमृतं दिवि इति, पूर्वस्मिन् वाक्ये त्रिपादस्यामृतं दिवि इति द्युसम्बन्धितया परमात्मा प्रतिपादितः इति कृत्वा त्रिपाद अस्य अमृतं दिवि, तत्र दिवि त्रिपादस्य अमृतं दिवि इत्यनेन किमुच्यते? अत्र दिविशब्दः वैकुण्ठपरः अप्राकृतस्थानविशेषे अस्य परमात्मनः पादत्रयं भवति इत्यर्थः। त्रिपाद अस्य पादत्रयं भवति कुत्र? दिवि। ज्ञातं वा? पूर्वस्मिन् वाक्ये गायत्री वा इदं तत्र एवं वदति। पूर्ववाक्ये त्रिपादस्य अमृतं दिवि इति वाक्ये द्युसम्बन्धितया परमपुरुषस्य निर्देशात् इदमपि द्युसम्बन्धि ज्योतिः स एवेति प्रत्यभिज्ञायते। कौक्षेय ज्योतिष ऐक्यम् उपदिष्टं किल इति चेत् फलाय तदात्मकत्व अनुसन्धानं गुणकामाधिकरणमस्ति किल, गुणकामाधिकरणं दध्नेन्द्रियकामस्य तद्वत् फलाय तदात्मकत्व अनुसन्धानविधिः। किञ्चित् फलम् उद्दिश्य कौक्षेय ज्योतिष ऐक्येन परमात्मनः अनुसन्धानं कर्तव्यम्, फलाय विधिः इति। अत्र एवम् उक्तमस्ति, इदं वाव तद्यदिदं
अस्मिन् अंतःपुरुषे ज्योतिः इत्युक्त्वा तस्यैषा दृष्टिः यत्र एतस्मिन् शरीरे संस्पर्शेन वृष्टिमानं विजानाति तस्यैषा श्रुतिः यत्र एतत्कर्णौ अपिगृह्य निनदमिव नतथुः इव अग्नेरिव ज्वलतः उपशृणोति तदेतद्दृष्टञ्च श्रुतं च चेत्युपासीत चक्षुष्यः श्रुतो भवति एवं वेद चक्षुष्यः श्रुतो भवति इति चक्षुष्यः नाम आभिरूप्यमत्वम् अभिरूपः भवति श्रुतो नाम कीर्तिमान् भवति इत्यर्थः अयं तु अत्यन्तं श्रुतः विश्रुतः इति वदामः किल इति अत्र फलम् उक्तमस्ति चक्षुष्य श्रुतो भवति इति फलम् तत्र उक्तं वर्तते पौक्षयज्योतिषः भगवदात्मकत्वं भगवता स्वयमेव उक्तम् अहं वैश्वानरो भूत्वा प्राणिनां देहम् आश्रितः प्राणापान समायुक्तः सन् पचाम्यन्नं चतुर्विधम् अन्नम् अहं पचामि इति छन्दोभिधानान्येद्येन्न तथा चेतोर्पणनिगमात् तथा हि दर्शनम् छन्दोभिधानात् तत्र ऐक्यम् अस्ति चेत् किमर्थम् अनुसन्धानमेव उक्तम् अनुसन्धानं तत्र अनुसन्धानं दृष्टिविधिर्न अनुसन्धानं तु सर्वथा दृष्टिविधिरिति वक्तुं न शक्यते दृष्टिः इति नास्ति छन्दोभिधानात् नेति चेत् न तथा चेतोर्पणनिगमात् तथा हि दर्शनम् पूर्वस्मिन् वाक्ये गायत्री वा इदं सर्वमिति गायत्र्याख्यं छन्दः अभिधाय गायत्री वा इदं सर्वं गायत्री इति छन्दः अभिधाय गायत्री इति छन्दः चतुर्विंशत्यक्षरा गायत्री चतुर्विंशत्यक्षरा गायत्री त्रिपदा गायत्री इति श्रुतिः बहुवारं वदति त्रिपदा नाम त्रयः पादाः यस्याः तदेतत् ऋचा अभ्यनोक्तम् इति उदाहृतायाः गायत्र्याः तावानस्य महिमा इत्यस्य ऋचोऽपि तदेतत् ऋचा अभ्यनोक्तम् तदेतत् गायत्री वा इदं सर्वम् इति अयं विषयः ऋचा अभ्यनोक्तम् ऋचापि अभिमुखीकृत्य अनुदितम् का सा ऋक् तावानस्य महिमा अतो ज्यायागश्च पूरुषः इत्यस्ति किल उदाहृतायाः इति गायत्री विशेषणं नास्ति उदाहृतायाः ऋचः छन्दोविषयत्वात् नात्र परमपुरुषाभिधानम् इयं ऋक् किं विषयिणी छन्दो विषयिणी गायत्री वा इदं सर्वम् इति छन्दः अभिहितम् अनन्तरं तदेतत् ऋचा अभ्यनोक्तम् इति ऋक् उदाहृता वर्तते तत्र ऋचः उदाहरणं कृत्वा तावानस्य महिमा इति अस्याः ऋचोऽपि छन्दोविषयत्वं स्वीक्रियते अस्याः ऋचोऽपि छन्दोविषयत्वं स्वीक्रियते नात्र परमपुरुषाभिधानम् इति चेत् तत्र परमपुरुषस्य अभिधानं नास्ति छन्दसः एव विषयत्वमस्ति परमपुरुषस्य विषयत्वं नास्ति गायत्र्याख्य छन्दोविषयकमेव अभिधानं चेत् पादस्य विषयभूतानि इत्यत्र पादाभिधानं गायत्र्या एव यतः तदेतत् ऋचा अभ्यनोक्तं गायत्री वा इदं सर्वम् इत्युक्त्वा पादोस्य तावानस्य महिमातो सर्वं तत्रैव अस्ति चेत् न तन्न तथा चेतोर्पणनिगमात् चेतोर्पणं नाम उपासनम् अनुसन्धानं चेतसः अर्पणं चेतोर्पणं तथा चेतोर्पणं तथा दृष्टिः गायत्र्यां ब्रह्मदृष्टिः कर्तव्या तथा तत्प्रकारेण दृष्टिः गायत्र्यां ब्रह्मदृष्टिः कर्तव्या
नात्र किं भवति न गायत्री शब्देन छन्दोमात्रमिह अभिधीयते छन्दोमात्रस्य सर्वात्मकत्व अनुपत्तेः छन्दोमात्रं सर्वात्मकं न भवति तर्हि गायत्री दृष्टिविधि क्रियते वरम आहरी दृष्टिर्नास्ति गायत्री सदृशे परमात्मने गायत्री सदृशे परमात्मने यत्सर्वं सर्वभूतचारणकत्वम् उच्यते तावारस्य महिमातो जायागश्च पुरुषः यत्सर्वं गायत्री विषयकं नास्ति गायत्री सदृश परमात्म विषयकं न गायत्री शब्देन छन्दोमात्रमिह अभिधीयते छन्दोमात्रस्य सर्वात्मकत्वानुपत्ते अपितु ब्रह्मण्येव गायत्री चेतोर्पणमिह निगम्यते ब्रह्मण्येव गायत्री चेतोर्पणं क्रियते ब्रह्मण्येव गायत्री चेतोर्पणं गायत्री नहीं गायत्री चेतन गायत्री अनुसंधान चेतोर्पणम् इत्यस्य अर्थः गायत्री अनुसंधानम् वदति ब्रह्मणि गायत्री सादृश्य अनुसंधानम् फलाय उपदिश्यते इत्यर्थः चेतोर्पण शब्दं निगम शब्दं च विवृण्वन् इति वदति चेतोर्पणं नाम सादृश्य अनुसंधानम् चेतोर्पण निगम तथा चेतोर्पण निगमात् निगम चेतोर्पण निगमात् गायत्री सादृश्य अनुसंधानम् निगम्यते उपदिश्यते फलाय उपदिश्यते तथा चेतोर्पण निगमात् चेतोर्पणस्य उपदेशात् फलाय उपदेशादित्यर्थः तत्र प्रश्नः क्रियते गायत्री सादृश्यं चतुष्पात्वरूपं गायत्र्याः त्रिपात्वं किल अस्ति इति चेत् तत्र वदति पादोस्य सर्वाभूतानि त्रिपादस्यामृतं दिवि इति चतुष्पदो ब्रह्मणः चतुष्पदया गायत्र्या च सादृश्यं वर्तते चतुष्पदा गायत्री भवति वा इति चेत् चतुष्पदा च गायत्री क्वचित् दृश्यते तां गायत्रीं वदति इन्द्रश्चीपतिः बलेन पीडितः दुश्च्यवनो वृषा समित्सु सासहिः इति चत्वारि वाक्यानि इन्द्रश्चीपतिः बलेन पीडितः तत्र छन्दोभिधानात् नेति चेत् छन्दसः अभिधानात् परमपुरुषस्य अभिधानं नास्ति न इति चेत् परमपुरुष अभिधानं न इति चेत् तथा चेतोर्पण निगमात् तथा गायत्री सादृश्येन अनुसंधानस्य उपदेशात् तथा हि दर्शनं नाम तथा हि अन्यत्र दर्शनम् इत्यर्थः तथा हि अन्यत्रापि सादृश्यात् छन्दोभिधायी शब्दः अर्थान्तरे प्रयुज्यमानो दृश्यते तथा हि दर्शनम् सादृश्यात् छन्दोभिधायी शब्दः अन्यत्र प्रयुज्यमानः दृश्यते गायत्री शब्दः छन्दोभिधायी शब्दः गायत्री सादृश्यात् ब्रह्मणि प्रयुज्यमानः अत्र तद्वत् विराट् इति शब्दः विराट् छन्दः माछन्द प्रमाछन्द प्रतिमाछन्दो श्रीविच्छन्द पंक्तिश्छन्दः इति बहूनि छन्दांसि वेदे प्रतिपादितानि तत्र विराट् इति छन्दः वर्तते तत्र विराट् छन्द सादृश्येन छन्दशब्दः विराट् शब्दः सः छन्दसादृश्येन अर्थान्तरे प्रयुक्तः वर्तते कथं संवर्गविद्यायां ते वा एते पञ्चान्ये दश सम्पद्यन्ते सैषा विराट् अन्नात् इत्यस्ति तत्र अन्नादि इत्यपि पाठः दृश्यते तत्र एवम् आशयः
अग्नि सूर्य चंद्र सलिलानि अग्नि सूर्य चंद्र सलिलानि वायौ लीयन्ते अधिदैवतम् अग्नि सूर्य चंद्र सलिलानि वायौ लीयन्ते अध्यात्मं वाक् चक्षुश्रोत्र मनांसि प्राणे संह्रियन्ते वाक् चक्षुश्रोत्र मनांसि प्राणे संह्रियन्ते अत्र पश्यन्तु अधिदैवतं किम् अग्नि वायु अग्नि सूर्य चंद्र सलिलानि अग्नि सूर्य चंद्र सलिलानि वायौ लीयन्ते वाक् चक्षुश्रोत्र मनांसि प्राणे लीयन्ते संह्रियन्ते पंच सन्ति किल देवा एते पंचान्ये दश संपद्यन्ते दशत्व संख्या विराट छंदसि प्रतिपादं दश वर्णाः दशाक्षरा विराट तत्र दश अक्षराणि भवन्ति अतः अत्रापि दशत्व संख्या वर्तते किल तत्रापि दशत्व संख्या वर्तते इति कृत्वा विराट छन्द सादृश्येन अध्यात्मम् अधिदैवतम् इति ये दश सन्ति तेषां विराट इति नामकरणं जातं विराट सादृश्येन एते अग्नि सूर्य चंद्र सलिल वायवः अधिदैवतानि तथैव वाक्चक्षुश्रोत्र मनांसि प्राणेन सह अध्यात्म शब्दितानि मिलित्वा दश भवन्ति तेषां विराट छन्द सादृश्यात् दशत्व संख्यया विराट छन्द सादृश्येन विराट इति नामकरणं कृतमस्ति सैषा विराट अन्नादित्युच्यते इतश्च गायत्री शब्देन ब्रह्मैव अभिधीयते विराट विषये अन्यदपि उदाहरणं पूर्वमीमांसायां वर्तते विराट सम्पन्नम् अग्निहोत्रं भवति इति विराट सम्पन्नम् अग्निहोत्रम् एकं वाक्यमस्ति तत्रापि दशत्व संख्याम् आदाय विराट सम्पन्नम् अग्निहोत्रम् इति उच्यते दशत्व संख्याम् आदाय भूतादिपादव्यपदेशोपत्तेश्चैवम् तत्र अनन्तरसूत्रम् एवं वर्तते भूतादिपादव्यपदेशोपत्तेश्च एवं भूत पृथिवी शरीर हृदयानि निर्दिश्य सैषा चतुष्पदा इति व्यपदेशः ब्रह्मण्येव गायत्री शब्दाभिधेये उपपद्यते तत्र सैषा गायत्री चतुष्पदा इत्युच्यते तानि तत्र पादशब्दाभिधेयानि चेत् भूत शरीर पृथिवी हृदयानि भूत शरीर पृथिवी हृदयानि निर्दिश्य सैषा एतैः इयं गायत्री चतुष्पदा जाता इत्युक्तौ एतैः चतुष्पदत्वं कस्य भवति ब्रह्मणा भवति भूत पृथिवी शरीर हृदयानि निर्दिश्य सैषा चतुष्पदा इति व्यपदेशः ब्रह्मण्येव गायत्री शब्दाभिधेये उपपद्यते भूतादि पाद व्यपदेश उपपत्तेश्च एवं भूतादीनां पादत्वेन यो व्यपदेशः तस्य व्यपदेशस्य उपपत्तेश्च एवं नाम परमात्म गायत्री शब्दस्य गायत्री सदृश परमात्मपरत्वेन स्वीकर्तव्यम् एवं सुतप्रकाशिकायाम् उक्तम् सर्वात्मकत्व अनुरोधेन उपक्रमस्थ गायत्रीपद अस्वारस्यं न न्याय्यम् इति शङ्कायाम् उपक्रम एव गायत्रीपरत्वे स्वारस्यहानिः इत्युच्यते अयम् आशयः तदुपरि उपक्रमः कश्चित् नास्ति गायत्री वा इदं सर्वमित्येव उपक्रमः तदुपरि ततः प्राक् उपक्रमे भूत पृथिवी शरीर हृदय रूपपादवत्वं नोक्तम् तेन सह एव उक्तमस्ति तत्सर्वं गायत्री शब्दाभिधेये छन्दसि नान्वेति इत्यर्थः इतः परम् अन्तिमसूत्रम्
उपदेशभेदात् नेति चेत् न उभयस्मिन्नप्यविरोधात् तत्र त्रिपाद् अस्य अमृतं दिवि अस्य परमात्मना द्विसम्बन्धिनः परमात्मना दिवि श्रीवैकुण्ठे अमृतं शाश्वतं त्रिपाद वर्तते त्रिपाद नाम त्रिपादी वर्तते इति तत्र दिवि इति द्युनिष्ठत्वेन त्रिपाद उक्ता त्रिपाद भूमिः श्रीवैकुण्ठक्षेत्रं द्विशब्देन उक्तम् तत्र त्रिपाद वर्तते भगवतः पादत्रयं वर्तते तर्हि भगवान् द्युलोके वर्तते इति अस्य अर्थः परन्तु अथ यतः परो दिवो ज्योतिर्दीप्यते इत्यत्र दिवः परः इति द्युलोकाद् उपरि वर्तते इत्युक्तं ज्योतिशब्दाभिधेयं वस्तु द्युलोकात् उपरि वर्तते इत्युक्तम् त्रिपादस्यामृतं दिवि इत्यत्र द्युलोके वर्तते इत्युक्तम् द्युलोकशब्दस्य वैकुण्ठम् इति अर्थवर्णनं क्रियताम् तथापि वैकुण्ठे वर्तते वैकुण्ठात् उपरि वर्तते इत्युक्तौ भेदः वर्तते किल उपदेशस्य भिन्नरूपत्वेन पूर्ववाक्योक्तं ब्रह्म परस्मिन् न प्रत्यभिज्ञायते त्रिपादस्यामृतं दिवि इति प्रथमवाक्यम् अथ यतः परो दिवो ज्योतिर्दीप्यते विशदपृष्ठेषु सर्वतपृष्ठेषु अनन्तरवाक्यम् अत्र ज्योतिषशब्देन यदुच्यते तत् त्रिपादस्यामृतं दिवि तत्र नोच्यते तर्हि अत्र ज्योतिषशब्देन अन्यत्किमपि उच्यताम् त्रिपादस्यामृतं दिवि इत्यत्र परमात्मा उच्यताम् तस्य चतुष्पात्वमस्तु सर्वं तस्य भवतु अस्य वास्तु इति चेत् वदति उभयस्मिन्नपि उपदेशे अविरोधात् उभयस्मिन्नपि उपदेशे अविरोधात् अर्थस्वभावैक्येन अर्थस्वभावो नाम धर्मः अर्थस्वभावो नाम लिंगम धर्मः तत् वस्तुतः धर्मः एक एव प्रत्यभिज्ञायाः अविरोधात् यथा वृक्षाग्रे श्येनः वृक्षाग्रात् परतः श्येनः इति उभयमपि उच्यते वृक्ष अग्रे श्येनः दिवि अमृतम् त्रिपादस्यामृतं दिवि वृक्षाग्रे श्येनः अथ यतः परो दिवो ज्योतिः दीप्यते दिवः परः ज्योतिः दीप्यते इत्यत्र वृक्षाग्रात् परतः श्येनः इति उदाहरणम् तस्मात् परमपुरुषः एव निरतिशय तेजस्कः ज्योतिषशब्दः अत्र निरतिशय दीप्तियुक्तं वस्तु आह इत्युक्तं किल सम्यक् भवद्भिः ज्ञातव्यम् अत्र ज्योतिषशब्देन प्रकाशः नोच्यते प्रकाशवत् वस्तु उच्यते अधिकरणसारावल्यामपि तेजोभीष्टम् इत्येव उक्तमस्ति अत्र निरतिशय तेजस्कः दिवः परो ज्योतिर्दीप्यते इति प्रतिपाद्यते एतावानस्य महिमा अतो ज्यायागिश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्य अमृतं दिवि इति प्रतिपादितस्य चतुष्पदः परमपुरुषस्य वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तपसस्तु पारे इत्यभिहित अप्राकृतरूपस्य तेजोपि अप्राकृतमिति तद्वत्तया स एव ज्योतिषशब्दाभिधेय इति नरवध्यम् तत्र पुरुषसूक्तमपि प्रमाणयति पादौ अस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि इति उक्त इति परमात्मा उक्तः सः चतुष्पाद पादोस्य विश्वाभूतानि एकः पादः विश्वाभूतानि त्रिपाद अस्य अमृतं दिवि त्रिपाद अस्य वर्तते अमृतं नित्यं वर्तते इति नित्यविभूति अतएव नित्यविभूतिः इत्युच्यते एवं चतुष्पाद परमात्मा जातः चतुष्पदः परमात्मनः
वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु द्वारे इति अभिहित अप्राकृत रूपस्य आदित्यवर्णं तमसस्तु पारे इति अप्राकृतं किञ्चित् रूपं वर्तते. अप्राकृतं रूपं न वर्णो न अप्राकृतः दिव्यमङ्गलविग्रहः वर्तते. तस्य तेजोपि अप्राकृतमेव. तस्य परमात्मनः यः अप्राकृतदिव्यमङ्गलविग्रहः तस्य दिव्यमङ्गलविग्रहस्य तेजः यतः परमात्मनः विभोः तेजः किमपि नास्ति. स्वरूपे तेजः किमपि नास्ति. स्वरूपे ज्ञानस्वरूपत्वं भवति. तेजः इति तु वक्तुं न शक्यते किल. स्वरूपे अतः इत्यभिहित अप्राकृतरूपस्य तेजः अपि अप्राकृतमिति तद्वत्तया स एव ज्योतिश्शब्दाभिधेयः इति निरवध्यम्. तद्वत्तया स एव ज्योतिश्शब्दाभिधेयः परमात्मैव ज्योतिश्शब्दाभिधेयः इति निरवध्यम्. तद्वत्तया नाम अप्राकृत तेजोवत्तया अप्राकृत ज्योति अप्राकृत ज्योतिष्मत्तया. ज्योतिश्शब्देन ज्योतिष्मान् उच्यते. इदमेव मुख्यं. चतुर्थाध्यायेपि अयं विषयः आगच्छति. तत्र पूर्वापरविरोधः इव भाति. अतः ज्योतिश्चरणाभिधानादि इत्यत्र निर्णयः सम्यक् कर्तव्यः. ज्योतिश्चरणाभिधानादि इत्यत्र ज्योतिश्शब्देन अप्राकृत तेजोयुक्तं ब्रह्म उच्यते इति. तर्हि कोऽर्थः अत्र पश्यन्तु. अत्र किम् उच्यते इति चेत् अत्र परमात्मा उच्यते. परमात्मनः स्वरूपं नोच्यते. परमात्मनः स्वरूपं नोच्यते. परमात्मनः यः दिव्यमङ्गलविग्रहः तत्र यत् तेजः वर्तते तत् तेजः आश्रित्य परमात्मा ज्योतिस्वरूपः इति उच्यते. एवं निर्णेतव्यम्. परमात्मा ज्योतिष्मान् कथं भवति? दिव्यमङ्गलविग्रहद्वारा. तदेव अस्मिन् अधिकरणे निर्णीतम्. ज्ञातं वा? किमर्थं मया एतत् सर्वम् उच्यते इति चेत् ज्योतिश्शब्देन परमात्मा स्वप्रकाशः तस्य कश्चित् प्रकाशः वर्तते इत्यादिमत्र न चिन्तनीयम्. परमात्मनः दिव्यमङ्गलविग्रहे या ज्योतिः वर्तते सा ज्योतिः अत्र उच्यते. अप्राकृतरूपस्य तेजोपि अप्राकृतमिति तद्वत्तया स एव ज्योतिश्शब्दाभिधेयः. एवञ्च निरतिशयदीप्तियुक्तं तेजः इति पूर्वं पठितं किल. तत्र दीप्तिशब्देन तेजः उच्यते अथवा तेजशब्देन दीप्तिः उच्यताम्. परन्तु दीप्तियुक्तत्वं वा तेजोयुक्तत्वं वा परम्परा एव भगवती अत्र उच्यते.